व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशैः प्लावयन्माम् आविर्भूयात्तनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। भवन्तः यथा जानन्ति साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य तत्रापि प्रथमपादस्य ज्ञाप्रातिपदिकात् इति सूत्रस्य व्याख्यानं चलति। अत्र पूर्वम् एतस्य सूत्रस्य विषये तावत् जिज्ञासा आसीत् यत् एतत् सूत्रं किमर्थम् अत्र ज्ञाप्रातिपदिकग्रहणं किमर्थं कृतं वर्तते तद्विषये भाष्यकारः समाहितवान् यत् यन्तात् आवन्तात् प्रातिपदिकात् स्वादयः प्रत्ययः यथा स्युः धातोः न भवन्तु एतदर्थम् एतत् सूत्रं स्वीक्रियते। अत्र ज्ञाप्रातिपदिकात् इत्यधिकारसूत्रं स्वीक्रियते इत्थम् अत्र उत्तरं कथितं वर्तते। भाष्यकारः एव तत्र कथयति एतत् प्रयोजनं ज्ञाप्रातिपदिकात् इत्यस्य न भवितुमर्हति। भवतः कथनम् एतदेव वर्तते यत् धातोः मा भुवन्, किन्तु कारणं किमस्ति यत् धातुः इत्यस्य अधिकारे यथा पूर्वदिने वे अस्माभिः समाहितं यतोहि धातोः ये विहिताः भवन्ति प्रत्ययाः तत्र धातोः कर्मणा समानकृतिकदिच्छायां वा इत्यत्र धातुः इत्यस्य अनुवृत्तिर्भवति। अनन्तरं तावत् तत्र धातोः क्रियासंव्यवहारे यङ् इति सूत्रेण धातोः अधिकारः चलति। अनन्तरं धातुः इति सूत्रमेव वर्तते अधिकारसूत्रं यत् नवतितमं सूत्रमस्ति तृतीयाध्यायस्य प्रथमपादस्य तस्य अध्याय समाप्तिं यावत् तस्य अधिकारः चलति। अस्मात् हेतोः तत्र तिङादयः प्रत्ययाः तथैव तव्यत्तव्यानि प्रभृतयः प्रत्ययाः एते केऽपि प्रत्ययाः तत्र ज्ञन्तात् आवन्तात् प्रातिपदिकात् न भवितुमर्हन्ति। अतः अत्र परिशेषात् तत्र तेभ्यः एव स्यात्, अर्थात् ज्ञन्तात् आवन्तात् प्रातिपदिकादेव तत्र एते स्वादयः स्युः, न तु धातोः भवितुमर्हन्ति न च तत्र तिङन्तात् भवितुमर्हन्ति। एतस्मिन् विषये यद्यपि तथा उत्तरं जायते पुनरपि तत्र प्रश्नः भवति भाष्यकारस्य तिङन्तात् तर्हि मा भूवन् इति उत्तरं ददाति। भवतु नाम कृत प्रत्ययः धातोः साक्षात् विधीयन्ते, किन्तु यत् तिङन्तं सिद्धं वर्तते यत् रूपम्, यतोहि तत्र धातोः तिङ् प्रत्ययः अथ च कृत प्रत्ययाः एते सर्वेपि धातोः भवन्ति। अतः एतेभ्यः तत्र धातुरूपप्रकृतिभ्यः एताभ्यः धातुरूपप्रकृतिभ्यः अत्र कृत प्रत्ययाः तिङ् प्रत्ययाः न भवेयुः इति वक्तुं शक्यते, किन्तु तिङन्तात् भवितुमर्हति। तिङन्तात् तर्हि मा भूवन् तिङन्तं यथा वर्तते पचति इति भवति, भवति इति भवति। यतोहि तिङन्तात् कथं भवितुमर्हति पूर्वं
एतस्य विषये चिन्तनं करणीयम्। किं तिङन्तात् स्वादिप्रत्ययाः भवितुमर्हन्ति न वा? यतोहि प्राप्तौ सत्यां निषेधः, प्राप्तौ सत्यां वारणं चेत् तिङन्तेभ्यः प्राप्तिरेव नास्ति। तर्हि तेभ्यः स्वादिवारणाय, स्वादिप्रत्ययवारणाय अत्र ज्ञातप्रातिपदिकात् इत्यस्य अधिकारस्य का आवश्यकता वर्तते? एतस्य विषये एतस्य प्रश्नस्य स्वरूपं समाधानं च प्रस्तौति प्रदीपकारः। सम्यक् ब्रूते सः। किं कथयति? कर्मादयः स्वादीनाम् अर्थः। कर्मादयः स्वादीनाम् अर्थः कथं भवन्ति? यथा भवन्तः जानन्ति यत् प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा अनेन प्रथमा विभक्ति सिद्ध्यति। उक्ते कर्तरि उक्ते कारके वा प्रथमा भवति। तर्हि प्रथमा विभक्ति उक्तेषु कारकेषु भवति इति कृत्वा तो कर्त्रादयः प्रथमा विभक्तेः अर्थः भवन्ति। कर्मणि द्वितीया इत्युक्ते कर्म द्वितीयार्थः भवति। कर्तिकरणयोस्तृतीया, अत्र तृतीया, प्रथमार्थः कर्तृर्थः करणार्थः भवति, करणार्थका भवति। एवमेव तत्र चतुर्थी संप्रदानार्थः तत्र चतुर्थी विभक्ति। एवमेव अपादानार्थिका अत्र पंचमी विभक्ति, संबंधार्थिका षष्ठी विभक्ति, एवं अधिकरणार्थिका अत्र सप्तमी विभक्ति। अतः एवं भूताः सर्वाः अपि विभक्तयः तत्तदर्थः तत्र बोधिकाः भवन्ति इति कृत्वा कर्त्रादयः स्वादीनम् अर्थः तत्र यथा पुत्रीय शब्दान्तर्भूत कर्म क्रिया वाचिनः कर्तरि लकारः उदपद्यन्ते। आत्मानं पुत्रमिच्छति इति पुत्रीयति इति भवति। पुत्रीय इत्यस्य सनाद्यन्ता धातुः धातु संज्ञायां जातायां कर्मादिषु अर्थेषु सस्वपि तत्र कर्म क्रिया वाचिनः अत्र कर्तरि लकारः उत्पद्यन्ते। तथा पचति शब्दात् कर्तृ विशिष्ट क्रिया वाचिनः अत्र कर्मादिषु अत्र द्वितीयादयः अत्र स्वादयः प्रत्ययः भवितुम् अर्हन्ति इति प्रश्नः। अथवा एकत्वादिषु विभक्त्यर्थेषु यथा एकः द्वौ बहवः इति एवं भवति। एवं प्रकृत्या तस्य अर्थस्य ज्ञाने सत्यपि एवं भवत्येव तिङाभिहितेष्वपि तत्र भवति। यथा कर्तुः अभिधानं सत्यामेव प्रथमा विभक्ति भवति। अतः भवति इत्यनेन कर्तुः अभिधानं जातं, तेन भवति इत्यनेन, यतोहि अत्र लकारह्यासः कर्तरि भवति, तेन भवति इति करोति, पठति, लिखति, एधते, वर्तते इत्यादि एते प्रयोगाः वर्तन्ते। तत्र यथा अत्र भवति देवदत्तः इत्यत्र तिङा कर्तुः उक्तत्वात् अत्र देवदत्तपदेन प्रथमा विभक्ति यथा भवति तथैव भवति इत्यस्मादपि स्यात् कर्तुः उक्तत्वात्। अत्र एकत्व विवक्षायां तत्र एकवचनं स्यात्, द्वित्व विवक्षायां द्विवचनं स्यात्, बहुत्व विवक्षायां बहुवचनं स्यात्। तन्न भवेत् इति कृत्वा अत्र ज्ञाप् प्रातिपदिकात् इत्यधिकारसूत्रं दीयते। एतदर्थं तिङन्तान् मा भूवन्निति इति विषयस्य तात्पर्यं कैयटः प्राह। नागेशभट्टः अत्र किमपि नूतनं न वक्ति इति कृत्वा तस्मिन् विषये विचारः न क्रियते। अग्रे तस्य प्रयोजनस्य परिहारं वदति भाष्यकारः। एकत्वादिषु अर्थेषु स्वादयो विधीयन्ते ते चात्र तिङोक्ता एकत्वादिति कृत्वा उक्तार्थत्वात् न भविष्यन्ति। तात्पर्यं किम्? भवतु नाम तत्र कर्तर्थः उक्तः इति भवतः कथनस्य आशयः। तेन अत्र एकत्व विवक्षायाम् एकवचनस्य, द्वित्व विवक्षायां द्विवचनस्य, बहुत्व विवक्षायां बहुवचनस्य प्रथमा विभक्तेः प्राप्तिः यत्र स्यात्। एवं यत्र कर्मणि लिकारः तत्रापि तथा भवितुमर्हेत् इति विषये अत्र एवं भूतम् उक्तं वर्तते। किन्तु यथा तत्र कर्म अर्थः उक्तः भवति, कर्तृ अर्थः उक्तः भवति, तथैव एकत्वादयः संख्याः अपि उक्ताः भवन्ति।
यथा भवति इत्यनेन यथा कर्तृलिखार तथा एकत्व संख्यायाः अपि विषयः तेन उच्यते। अतः अत्र संख्या विभक्त्यर्थः इति यत्र पक्षः तस्मिन् पक्षे तिङ्गैव अत्र संख्या विहिता अतः उक्तर्थत्वात् अत्र स्वादयः न भवितुमर्हन्ति। अतएव स्वादयः न विदितस्य एकत्वादि शर्ते स्वादयः विधीयन्ते ते च स्वादयः यतो संख्या विभक्त्यर्थः इति नियम पक्षे अत्र विचारः वर्तते। ते चात्र तिङोक्ताः एकत्वादयः तो ते एकत्वादयः तिङोक्ताः तिङा कथिताः वर्तन्ते। अतः उक्तार्थानाम् अप्रयोगः इति नियमात् अत्र तिङन्तात् स्वादिनां विधानं न भवितुमर्हति उक्तार्थानाम् अप्रयोगः इति नियमात्। इत्थं समाहितम्। अत्रापि कैयटग्रन्थः उद्योतग्रन्थः ग्रन्थद्वयम् अवलोकनीयं वर्तते। यतो भूयान् विचारः तेजसोहरा विचारत्र वर्तते। तत्र कैयटः कथयति संख्या विभक्त्यर्थः सा च तिङैव अभिहिता इत्यर्थः स्वादयः न भवन्ति एकादिभ्यस्तु वचन ग्रहणात् यत्न्यात् संख्यावाचिभ्योऽपि प्रथमा भवति। एकत्वादि एकादिभ्यस्तु वचन ग्रहण सामर्थ्यात् यत्न्यात् संख्यावाचिभ्यो प्रथमा भवति। न च पचति शब्दात् कर्तृविधायिनः कर्मादिषु द्वितीयादीनाम् उत्पत्तिर्युक्ता। अत्र प्रश्नः पचति शब्दात् कर्तृविधायिनः कर्मादिषु अत्र द्वितीयादीनाम् उत्पत्तिः स्यात् यतो हि अत्र कर्तर्थः अत्र उक्तः भवति कर्माद्यर्थः सु अनुक्ताः एव सन्ति। एवं पचति इत्यस्मात् तत्र द्वितीयादीनां विभक्तीनां तत्र उत्पद्यते यतो हि अत्र एकत्व संख्या उक्ता वर्तते प्रथमा विभक्ति तत्र कर्ता उक्तः वर्तते किन्तु अत्र कर्मादि अनुक्ताः सन्ति यथा कर्मादिषु तत्र द्विवचनं बहुवचनं एतस्य योजनं कर्तुं शक्यते। एतस्मिन् विषये उच्यते न हि द्वेकक्रियापेक्ष भिन्न साधनाभिधायिनोः एकस्मिन् पदे अनुसहाय भावः युक्तः इति वदति। न हि एकक्रियापेक्ष भिन्न साधनाभिधायिनोः एकक्रियापेक्ष भिन्न साधनाभिधायिनोः एकस्मिन् पक्षे अनुसहाय भावः क्वचिदपि उक्तः नास्ति अर्थात् तथा न कर्तुं शक्यते। तर्हि प्रश्नः भवति पुत्री इत्यत्र तु पुत्रकर्मक इति कर्मकेच्छा इति अर्थम् आत्मानं पुत्रम् इच्छति इति पुत्री इति भवति। अत्र प्रतीयशब्दात् तत्र पुत्रकर्मकेच्छा इति तस्य अर्थः वर्तते। तो प्रतीयशब्दात् कथं भवति अत्र लकारः पुत्रीयति रूपं कथं जायते इति प्रश्नः उदेति। तस्मिन् विषये उच्यते जीवत्यादिधातुवद् विशिष्ट क्रियावाचीति यथा जीवति जीव प्राण धारणे जीवति इत्यस्य अर्थः किं प्राणं धारयति। तो अत्र प्राण कर्मक धारणम् इत्यर्थः जीव धातुः भवति। तो अत्र धात्वर्थे एव क्रोडीकृतः सः अर्थः भिन्नतया तस्य ग्रहणं न भवति। यथा जीव प्राण धारणे इत्यधातोः तत्र प्राण कर्मक धारण रूपः अर्थः एव तत्र जीव पदार्थः जीव धात्वर्थः इति रूपेण यदा स्वीक्रियते तर्हि धात्वर्थे एव तस्य स्वीकारात् पृथक्तया तस्य कर्मणः प्रतीतिर्न भवति। एवमेव अत्रापि पुत्रीय इत्यत्रापि तथैव भवति। फलतः पुत्री शब्दः जीवत्या धातुवत् विशिष्ट क्रियावाची इत्येव स्वीक्रियते। तत्र कर्मणः तत्र यथा जीवति तत्र जीव प्राणधारणं नाम प्राणकर्मकं धारणम् एवं रूपेण तत्र कर्मणः प्रतीति एवमेव पुत्रकर्मिका इच्छा। तो पुत्रकर्मिका इच्छा इति यः अर्थः पुत्री इत्यस्य वर्तते तत्र कर्मणः अपि प्रतीतिर्भवति। एवमेव जीव प्राणधारण इत्यत्र प्राणकर्मकधारणरूपः यः अर्थः प्रतीयते सः धातुः विशिष्टार्थः इति स्वीकरणीयम्। भिन्नतया तस्य प्रतीतिर्न भवति इत्यर्थः। अतः अत्र कर्तरिलकारोत्पत्तिः तत्र भवितुमर्हति तत्र कश्चन विरोधो न वर्तते। अतएव अत्र तत्र
कैयटः कथयति पुत्री शब्दसु जीवत्यादि धातुवद् विशिष्ट क्रियावाची इति ततः कर्तरिलकारोत्पत्तिः अविरुद्धा वर्तते। पश्यन् विरोधः नास्ति। तात्पर्यं किमस्ति? अनभिहिताधिकाराच्च तिङ्गभिहिते साधने स्वाद्युत्पत्तिः। अनभिहिताधिकारात् अत्र सर्वत्र अनभिहिते इत्यस्य अधिकारः वर्तते। कर्मणि द्वितीया, कर्तिकरणे तृतीया, संप्रदाने चतुर्थी, अपादाने पंचमी, सप्तम्यधिकरणे च तत्र सर्वत्रापि अनभिहित इत्यस्य अधिकारः वर्तते। तो तिंग अभिहिते साधने स्वाद्युत्पत्ति, तिंग अभिहिते साधने यत्र साधनं तिंग अभिहितं वर्तते तत्र स्याद्यनुत्पत्ति, तत्र स्वादेः अनुत्पत्ति भवति, अर्थात् तत्र सु औजस् इत्येषां तत्र प्रवृत्तिर्न भवति इत्यर्थः। एवम् अत्र चिन्तितम्। अत्र नागेशः किञ्चित् अनभिहिताधिकाराच्च तिङ्गभिहिते साधने स्वाद्यनुत्पत्तिः इति यत् कथनं वर्तते तस्मिन् विषये किञ्चित् ब्रवीति। नागेशः किञ्चित् भिन्नं ब्रवीति। किं ब्रवीति तावत्? अत्रेदं चिन्त्यं पचति पश्य इत्यादौ क्रियाया अपि कर्मत्वात् भाष्योक्त एव समाधिर्युक्त इति न चौत्सर्गिकमेकवचनं युक्तं न केवला प्रकृति इति निषेधेन यत्र केवल प्रकृति प्रयोगः न प्राप्तः तत्र तत्प्रवृत्तौ अपि अन्यत्र तत्प्रवृत्तौ मानाभावात् प्रकृतित्वं च प्रत्ययविधिद्वेषतावच्छेदकावच्छिन्नत्वम् एतदधिकाराभावे हि प्रत्ययान्तरानभीत संख्याकारकत्वम् उद्देशतावच्छेदकं न चेदं तद्वच्छिन्नमिति नैतद्विषये तन्निषेध प्रवृत्तिः अव्ययेभ्यस्त्वव्ययादाप्सुप इति ज्ञापकात् कस्यचित् उत्पत्तौ आवश्यिकायाम् औसरिकं तदेव भवति पचन्ति रूपम् इत्यादौ अपि पूर्वोत्तर तद्धितानां सुप्रकृतित्व निर्णयेन अस्या प्रकृतित्वात् न केवलस्य इत्यादि निषेध प्रवृत्ति सुपपादा तृतीयाद्येकवचनं तु तु अत्रानभिहितान्नेति भावः अतएव सुप्तिगन्तविसूत्रे तिङ्ग्रहणं चरितार्थम् इति नागेशः लिखति। वयम् एतस्मिन् विषये विचारयामः किम् एतल्लेखनं वर्तते किञ्चेत् तस्य तात्पर्यमस्ति। अत्र अनभिहिताधिकारा च तिङ्गभिहिते साधने स्वाद्यनुत्पत्तिः इति कैयटस्य कथनं वर्तते। अनभिहिताधिकारस्य तत्र सत्त्वात् यदा कारकं साधनं नाम कारकं तो तिङ्गभिहिते कारके तत्र स्वाद्युत्पत्तिर्न भवति अभिहितत्वात् इति कथनस्य आशयः। अत्र एतस्मिन् विषये एका शंका अपि उत्थापिता नागेशेन। ननु एवं तिङ्वाच्ये एव साधने स्वादयः स्युः, तिङ्वाच्ये एव साधने तत्र स्युः अनभिहिते तत्रेदं चिन्त्यं पचति पश्य इत्यादौ क्रियायापि कर्मत्वात् भाष्योक्त एव समाधिर्युक्ता, अर्थात् केवलं तत्र कर्मणि अनुक्ते कर्मणि द्वितीया भवति इति कथनस्य आशयः वर्तते। अत्र पचति पश्य देवदत्तः पचति पश्य इति प्रयोगः। एवमेव तत्र अतिरिक्त कश्चन अन्योपि प्रयोगः आगतः वर्तते। पश्य मृगो धावति इति वर्तते, पचति भवति इति वर्तते। पचति पचति क्रिया भवति इति रूपेण प्रयोगः भवति। पचति पश्य अर्थात् कथं विचित्र रूपं पाकं करोति अयं जनः या इयं स्त्री तां पाचन क्रियां पश्य इति पचति पश्य इत्यत्र भवति। तो अत्र स्वाद्युत्पत्ति कथं न भवितुमर्हति, यतोहि पचति अत्र कर्म अनेन कर्म उच्यते, दर्शनक्रियायाः कर्म भवति पचति इति पदम्। तो क्रिया अपि कर्मत्वात् भाष्यः तत्र क्रियापि कर्म इत्युक्तं वर्तते। तो क्रियापि कर्म यदा वर्तते तर्हि अत्र कथं न स्वाद्युत्पत्ति भवितुमर्हति, यतोहि अत्र तु तथा नास्ति। पचति इति पदेन कर्म नोच्यते।
दर्शन क्रिया निरूपित कर्मत्वं तत्र आयाति इति कृत्वा तत्र कर्मणः सत्व कर्म संज्ञायां जातायां तत्र कर्मणः अनुक्तत्वात् तत्र द्वितीया विभक्तिः करणीया इति अत्र स्यात्। तर्हि अत्र वदति नागेशभट्टः कि अत्र समाधानं यद् वर्तते तत्समाधानं भाष्य दृष्ट्या उपपादनीयं वर्तते। भाष्यकार अत्र किं समाधानं कृतवान् इत्यस्मिन् विषये तद्विषये तृतीयाध्याये यत् एतस्य विवेचनं तत्र कृतं वर्तते क्रियापि कर्म एतस्मिन् विषये तत्र विवेचनं तस्य दत्तं वर्तते तत्र अवलोकनीयं भवद्भिः सर्वैः तस्मिन् विषये। यद्यपि अत्र प्रश्नः भवति अत्र औत्सर्गिकम् एकवचनं कर्तुं शक्यते किन्तु कुत्र औत्सर्गिकम् एकवचनं भवति तो औत्सर्गिकम् एकवचनं तत्रैव भवति यत् सः शब्दः अत्र निर्विभक्तिकः स्यात् तदा औत्सर्गिकम् एकवचनं क्रियते। अत्र तु तथा नास्ति। अत्र तु पचति पदं वर्तते तिङन्तत्वात् न च औत्सर्गिकम् एकवचनं युक्तं यतोहि तत्रैव वर्तते न केवला प्रकृतिः इति निषेधेन यत्र केवल प्रकृतिप्रयोगः न प्राप्तः तत्र तत्प्रवृत्तौ तथा क्रियते। अन्यत्र तत्प्रवृत्तौ किमपि प्रमाणं नास्ति। एवं करणीयं। तात्पर्यं केवलं प्रकृतिरूपस्य प्रयोगस्य यत्र प्राप्तिः केवलं प्रत्ययरूपस्य प्रयोगस्य यत्र प्राप्तिः तत्रैव न केवला प्रकृतिप्रयोगः न च केवलः प्रत्ययः एवं रूपेण भाष्यस्य कथनं तत्र जायते तया रीत्या तथा समाधानं वक्तुं शक्यते। अत्र तु तथा नास्ति अतः अत्र तथा न कृतं। तत्र प्रश्नः भवति का नाम प्रकृतिः प्रकृति पदेन कस्य ग्रहणं भवति तद्विषये प्रकृतित्थं च प्रत्ययविधिद्देशतावच्छेदकावच्छिन्नम् अर्थात् प्रत्यय विधौ यत् उद्देश्यं भवति अत्रैव उद्देश्यतावच्छेदकावच्छिन्नम् इत्युक्तं वर्तते। यतोहि प्रत्ययाः विविधाः सन्ति तो अत्र सर्वासां प्रकृतीनां ग्रहणम् अत्र भवति। तो प्रत्यय विद्युद्देशतावच्छेदकावच्छिन्नत्वं प्रत्यय विद्युद्देशतावच्छेदकं यद् वर्तते तदवच्छिन्नम् अर्थात् सम्पूर्णाः ये प्रत्ययाः तेषां समेषां प्रत्ययानां यथा उद्देश्यं ये तत्र उद्देश्याः याः तत्र उद्देश्याः भवन्ति ताः सर्वाः प्रकृतित्वेन गृह्यन्ते इत्यर्थः। चेत् अत्र ज्ञाप्रातिपदिकात् इत्यधिकारः न क्रियते तर्हि किं स्यात् त उच्यते एतदधिकाराभावे हि प्रत्ययान्तरा नभिहित संख्याकारकत्वम् उद्देश्यतावच्छेदकम्। यदा एतस्य सूत्रस्य अधिकारः न क्रियते ज्ञाप्रातिपदिकात् तर्हि अत्र उद्देश्यतावच्छेदकं किं स्यात् इति प्रश्नः जायते। उद्देश्यतावच्छेदकानाम् उद्देश्य तत्र उद्देश्यत्व धर्मः उद्देश्यं तस्य धर्म उद्देश्यतावच्छेदकः अर्थात् प्रकृतित्व रूपं स्वरूपं यत् भवति तदेव उद्देश्यतावच्छेदकं जायते। तो प्रत्यय अत्र एतदधिकार प्रत्ययान्तरा नभिहित संख्याकारकत्वं प्रत्यय अर्थात् प्रत्ययान्तरा नभिहित अन्येन प्रत्ययेन यस्य संख्याकारकत्वम् अनिभिहितं वर्तते तदेव अत्र उद्देश्यतावच्छेदकं भवति। एतदधिकाराभावे अर्थात् ज्ञाप्रातिपदिकास्य अधिकारः न भवति चेत् तर्हि तत्र उद्देश्यतावच्छेदकं किं स्यात् तो प्रत्यान्तरा अर्थात् अन्य प्रत्ययेन यस्य शब्दस्य तत्र संख्याकारकं च कथितं नास्ति तथा भूतं शब्दस्य रूपम् उद्देश्यं भवति एतस्य तत्र स्वादीनां प्रत्ययानाम्। अतएव अत्र उक्तं वर्तते प्रत्ययान्तरा नभिहित संख्याकारकत्वम्
उद्देश्यतावच्छेदकम् न चेदं तदवच्छिन्नम् किन्तु अत्र किमस्ति पचति इत्यत्र तत्र ति प्रत्ययेन कारक संख्यायाः अभिहितत्वं वर्तते। अतः तादृश अर्थात् प्रत्ययान्तरानभिहित संख्याकारकत्वं रूपं यद् उद्देश्यतावच्छेदकत्वं तत् पचति इत्यत्र नास्ति। अतः अत्र तस्य प्राप्तिरेव न वर्तते इत्यर्थः। न चेदं तदवच्छिन्नं एतद्विषये तन्निषेध न तैतद्विषये निषेधः प्रवृत्तिः अर्थात् तन्निषेधः प्रवृत्तिः अत्र न भवति। तदा उच्यते अव्ययेभ्यः कथं भवति सुउत्पत्तिः तत्रापि तत्र किमपि न भवति। तदा उच्यते अव्ययेभ्यः तत्र ज्ञापकं वर्तते अव्यादाप्सुपः। अव्यादाप्सुपः इति ज्ञापकात् अत्र कस्यचित् उत्पत्तौ अवश्यिकायाम् औत्सरिकं तदेव भवति। तत्र कस्यचित् उत्पत्तौ किं करणीयं तत् औत्सरिकम् एकवचनं तत्र भवति प्रथमाचा विभक्तिर्भवति एवं रूपेण अत्र कल्प्यते। अव्यादासुपः इति सूत्रेण सुपल्लोपम् आदाय तथा परिकल्पनं जायते इत्यर्थः इति ज्ञातव्यं वर्तते। अग्रे तावदस्ति भवतु नाम तथा किन्तु पचति रूपम् इति भवति, पचति कल्पम् इति भवति, पचति तमम् इति भवति, पचति तराम् इति भवति। एते प्रत्ययाः यदा ज्ञाप प्रातिपदिकात् इत्युच्यते तर्हि तिङन्तेन कल्पम् देशीयर् एवमेव तपप् तरप् एतेषां प्रत्ययानां रूपप्रत्ययानाम् एतेषां प्रत्ययानां विधानं तिङन्तात् कथं भवितुमर्हति इति प्रश्नः जायते। एतद्विषये वदति नागेशः पचति रूपम् इत्यादौ अपि पूर्वोत्तर तद्धितानां सुप्रकृतित्व निर्णयेन पूर्वोत्तर तद्धितानां अर्थात तद्धित प्रत्ययेन तादृश प्रकृतित्वं तत्र स्थाप्यते तिङन्तात् भवति एव रूपेण तत्र ब्रूते। तो एवं यथा तत्र एवं भवति यथा विभाषासुपो बहुत पुरस्तात् अनिर्भीतानां तद्धित विशिष्टानां सुप्रकृतित्वं भवति सुबन्तात् जायते। एवं क्वचित् तिङन्तेभ्यः तथा क्रियते तथैव तथापि विधानं भवति तथा एवं भूतं तत्र स्वरूपं ज्ञायते। तो पूर्वोत्तर तद्धितानां सुप्रकृतित्व निर्णयेन अस्या प्रकृतित्वात् अर्थात् तेन तत्तसूत्रेण तथा विधानं भवति इत्यर्थः। यदा तेन सूत्रेण विधानं भवति तदा तेषां प्रकृतित्वमपि आयाति। तो तस्य प्रकृतित्वस्य तत्र सत्त्वात् तथा विधानं तत्र भवति इत्यर्थः। एतस्य तात्पर्यम् आयाति। अत्र यथा सूत्रं वर्तते अत्र तिङश्च इति सूत्रं वर्तते। तिङश्च इति सूत्रं किं करोति? तिङश्च इति सूत्रं तत्र तम प्रत्ययं करोति। अतिशारेत अवश्यनो इत्यस्य अनन्तरं तिङश्च इति सूत्रं वर्तते। तो एवं तिङश्च इति सूत्रं तत्र पचति तमम् इति रूपं साधयति। एवं द्विवचन विभज्योपय तर्वीय सुनौ अत्र तिङश्च इत्यस्य अनुवृत्तेः सत्त्वात् अत्रापि पचति तराम् इति रूपं जायते। एवमेव तत्र तिङन्तस्य उद्देश्यत्वेन सत्त्वात् तरप्रत्यय निरूपित प्रकृतित्वं तम प्रत्यय निरूपित प्रकृतित्वं तिङन्तेषु जायते इति कृत्वा तत्र तादृश तत्र उद्देश्यतावच्छेदकाक्रान्तत्वात् अत्र तत्प्रत्यये प्रत्ययाः भवन्ति इत्यर्थः इदमेव ज्ञायते। अतएव अत्र तृतीयात् एकवचनं तु अनभिधानात् न
तृतीया एकवचनमपि तत्र न भवति। कथम्? अनभिधानात्। अतएव सुप्तिगन्ताम् इति सूत्रे, सुप्तिगन्तम् इति सूत्रे तत्र तिङ्ग्रहणमपि कृतं वर्तते। अन्यथा किं स्यात्? यदा तिङन्तेभ्यः अपि स्वादिप्रत्ययानां विधानं स्यात् तर्हि सर्वे सुबन्त शब्दाः, सर्वे तिङन्त शब्दाः, सर्वेपि सुबन्ताः एव स्युः। तर्हि सुबन्तं पदमिरुति इति सूत्रं स्यात्। तिङ् इति कथं ग्रहणं तत्र तिङन्त इति ग्रहणं कथं क्रियते? तत् तिङ् ग्रहणं भवति। तेन ज्ञायते यत् सुवुत्पत्तिः तिङन्तात् न भवति इति कृत्वा तेषां पदसंज्ञा विधानार्थम् अत्र तिङ्ग्रहणं चरितार्थं भवति। एवम् अतीव सम्यक्तया नागेशभट्टः एतस्य व्याख्यानं विदधाति। अनेन कैयट कथनम् अत्र चिन्तनीयं भवति। अत्र विचारः कश्चन करणीयः। किं कैयटस्य यत् कथनं वर्तते, अनभिहिताधिकाराच्च तिङ्गभिहिते साधने स्वाद्यनुत्पत्तिः इति यत् कथनं वर्तते, तद् उचितं वा अनुचितं वा? नागेशदृष्ट्या यदा विचार्यते तत् अनुचितं भवति। यतोहि अत्र अभिहितात्तपि तस्य कर्मसंज्ञा जायते, तर्हि कर्मसंज्ञा भवति, किन्तु द्वितीया कथं न भवति इत्यादि वक्तुं शक्यते। यतोहि अत्र कारणमित्थमस्ति, अत्र कर्मत्वं तु वर्तते, किन्तु अत्र कर्मत्वम् उक्तं तत्र नास्ति। अतः कर्मसंज्ञा तु जायते, कारकत्वं तु भवति, किन्तु सुवुत्पत्तिर्न भवति। कारणं किं? सुवुत्पत्तेः कारणं तत्र प्रकृतित्वम् एव न तथा रूपेण जायते। अतः अत्र सामान्येन तत्र कर्मसंज्ञा तत्र विभक्त्युत्पत्तिर्न भवति इति तु वक्तुं शक्यते, किन्तु कर्मसंज्ञा न भवितुमर्हति, अर्थात् कारकत्वं न जायते, द्वितीयादयः विभक्तयः न भवन्ति इति तत्र न वक्तुं शक्यते। यतोहि भाष्यानुसारि एतस्य व्याख्यानं तदा भाष्यरीत्या एव समाधानम् एतस्य उचितं वर्तते इति रीत्या एतस्य समाधानं तत्र करोति नागेशभट्टः, कैयटस्य स्वरीत्या करोति। एवं रूपेण अत्र वक्तुं शक्यते। यद्यपि सामान्यदृष्ट्या तत्र भिन्नता प्रतीयते, किन्तु यदा विशेषविचारः क्रियते तर्हि कैयट कथनमपि कदाचित् तत्र तर्कहीनं नास्ति इति वक्तुं शक्यते। अग्रे तत्र विचारः भवति टावादयस्तर्हि तिङन्तात् मा भुवन् इति। अधुना विचारः यः सः जातः स तत्र प्रातिपदिकात् इत्यस्य विषये। टावादयस्तर्हि मा भुवन्, यतोहि ज्ञाप् प्रातिपदिकात् इत्युक्ते तत्र ये टावादयः प्रत्ययः, स्त्री प्रत्ययः, टावादयः नाम स्त्री प्रत्ययः, 9 स्त्री प्रत्ययाः सन्ति। टाप, चाप, डाप, गी, गीस, गीन एवमेव ऊं प्रत्ययः, ति प्रत्ययः, एतौ 8 प्रत्ययाः सन्ति। अपरश्च प्रत्ययः श्फ, प्राचाम श्फः तद्धिता इति, श्फ पतितः। एवं रीत्या 9 प्रत्ययाः स्त्री प्रत्ययाः भवन्ति। यद्यपि एतस्य रूपं भिन्नं वर्तते, श्फ प्रत्ययान्तादपि तत्र षित्वात् गीष् प्रत्ययः भवति, तथापि स्वतन्त्रतया श्फ प्रत्ययस्य स्त्रीत्ववीक्षापि प्रातिपदिकम् इति कृत्वा सोऽपि स्त्री बोधक प्रत्ययः वर्तते इति वक्तुं शक्यते। तो टावादयस्तर्हि तिङन्तात् मा भुवन् एतदर्थं ज्ञाप् प्रातिपदिकात् इत्यस्य अधिकारः करणीयः इति प्रश्नः। उच्यते स्त्रियां टावादयो विधीयन्ते यत् स्त्रीद्योत्ये इत्युक्तं वर्तते। स्त्रीद्योत्ये तत्र टाप् भवति, गीप् भवति, चाप् भवति, डाप् भवति, गीन् भवति, एवं रूपेण तत्र ते प्रत्ययः विधीयन्ते। कदा? स्त्रियां द्योत्ये। पचति इत्यस्मात्, गच्छति इत्यस्मात् स्त्रीत्वस्य विविक्षा एव न भवति, तर्हि स्त्रियाम् अद्योत्यायां पचति प्रभृतिभ्यः तिङन्तेभ्यः
अत्र टावादयः कथं स्युः न च तिङन्तस्य स्त्रीत्वेन योगः अस्ति। अतः अत्र एतदपि न वक्तुं शक्यते यत् टावादयः तिङन्तात् न मा भुवन् एतदर्थं ज्ञाप्राप्तदित्याधिकारी। स्त्रियां टावादयः विधीयन्ते न तिङन्तस्य स्त्रीत्वेन योगः अस्ति, अतः तथा न भवितुमर्हति। अत्र कैयटः एतस्य व्याख्यानविषये कथयति क्रियाप्रधानत्वात् आख्यातस्य क्रियायाश्च असत्त्वभूतत्वात् सत्त्वधर्मेण लिंगेन अयोगः। अर्थात् तिङन्तं यद् वर्तते तत् क्रियाप्रधानं भवति। क्रिया कीदृशी वर्तते? असत्त्वभूता क्रिया वर्तते। तत्र पुंस्त्व स्त्रीत्व नपुंसकत्व एतेषां लिंगानां सम्बन्धः कदा भवति? यत् सत्त्व वर्तते, सत्त्वं सत्त्वधर्मेण लिंगेन योगः भवति। यः सत्त्वं वर्तते द्रव्यवाचकं भवति, तेनैव लिंगस्य सम्बन्धः जायते। क्रिया कीदृशी वर्तते? असत्त्वभूता वर्तते। असत्त्वभूतो भावस्य तिङ्पदैरभिधीयते एव रूपेण प्रतिपादितमस्ति। अतः अत्र लिंगस्य सम्बन्धः एव नास्ति असत्त्वभूतत्वात्। सत्त्वभूतेन लिंगस्य सम्बन्धः भवति। अत्र द्रव्य धर्म लिंग ग्रहण योग्यत्व नियतत्वात् शब्दशक्तयः याः भवन्ति तद्द्रव्य धर्म लिंग ग्रहण योग्यता यत्र नियता भवति तत्र तादृश शब्दशक्तेः प्रयोगः भवति। अतएव अत्र भर्तृहरि कथयति एकत्वेपि क्रियाख्याते साधनाश्रय संख्यया भिद्यते न तु लिंगाखो भेद तत्र तदाश्रयः तस्माद् उपस्थितेप्यर्थे कसचित् प्रतिबध्यते शब्दशक्तिर्नत्वेष शास्त्रे अन्वाख्यायते विधि। क्रियाख्याते अर्थात तिङन्ते एकत्वेपि क्रियाख्याते अर्थात शोभनं पचति इत्यादौ क्रिया विशेषणस्य नपुंसकत्वं वर्तते, किन्तु क्रियाः नपुंसकत्वं न भवति। कथं न भवति? तत्र क्रियायाः असत्त्वभूतत्वात्। क्रिया तत्र असत्त्वभूता वर्तते। साधन साधनाश्रय संख्यायाः क्रियाख्याते संबंधः तु भवति, किन्तु लिंगाख्या भेदः तदाश्रयः तत्र न जायते। तस्मात् उपस्थितेपि अर्थे अर्थस्य तत्र उपस्थितेपि कस्यचित् प्रतिबध्यते। तत्र कश्चन तत्र प्रतिबाधनं भवति। कथम्? असत्त्वभूतत्वात् आख्यातस्य। तो शब्दस्य शक्तिर्न त्वेष शास्त्रे अन्वाख्यायते। तो शब्दस्य शक्तिः तत्र एष तत्र न तु एष तत्र एष न एवं शब्दस्य शक्तिः न अन्वाख्यायते शास्त्रे शब्दस्य शक्तिर्नान्वाख्यायते एष विधिः। अयं विधिः वर्तते। तत्र लिंगस्य योगः तिङन्ते न भवति इत्यर्थः। यथा शोभनं पचति इत्यत्र क्रिया विशेषणस्य कर्मत्वं क्लीबत्वं च इति रीत्या शोभनं पचति इत्यत्र शोभन इत्यत्र योगः लिंगस्य भवति, किन्तु पचति इत्यत्र न भवति, न तु क्रियायाः। अतएव शोभनं पचति इत्यत्र उक्त क्रिया विशेषणस्य नपुंसकत्वं न तु क्रियायाः नपुंसकत्वं। पचति रूपं पुनः कथं भवति नपुंसकलिंगत्वं? तो पचति रूपम् इत्यादौ तु रूपाद्यन्तार्थस्य क्रियायाः शब्दशक्ति स्वाभाव्यादेव नपुंसकत्वं। पचति रूपम् इत्यादौ रूपाद्यन्तार्थस्य क्रियायाः शब्दशक्ति स्वभावः तादृशा वर्तते नपुंसकत्वं सिद्ध्यति। अर्थात् तत्र द्रव्य स्वरूपस्य तत्र प्राप्ति भवति। नाना रूपा ही शब्दानां शक्तयः न सामान्यतः दृष्टेन अनुमानेन व्यवस्थापयितुं शक्यन्ते। शब्दस्य तत्र यः शक्तयः वर्तन्ते तत्र नाना रूपाः वर्तन्ते, विविधाः रूपाः तेषां सन्ति, तत्र विविध रूपाणि सन्ति। तो न सामान्यतः दृष्टेन अर्थात प्रत्यक्ष प्रमाणे
अनुमानेन अनुमान प्रमाणे तेषां व्यवस्थापनं न कर्तुं शक्यते, अर्थात् शब्द प्रमाणेनैव तेषां तथा विधानं कर्तुं शक्यते। अनेनैव न्यायेन धातोः टावादीनाम् उत्पत्तिर्न भवति इति व्याख्यानं करणीयम्। अत्र यद्यपि भूयान् विचारः अत्र वर्तते नागेशभट्टस्यापि, किन्तु अनेनैव तस्य स्पष्टत्वात् तस्य पुनः अतिरिक्ततया व्याख्यानं न क्रियते, यतोहि तत् समयसाध्यम् अधिकं वर्तते इति कृत्वा अत्रैव तत्यज्यते इत्यर्थः। अणादयस्तर्हि तिङन्तान् मा भूवन् इति। अत्र पूर्वं प्रश्नः आसीत् यत् स्वादयः न भवन्तु तेषां निराकरणं जातम्। अनन्तरं तत्र टावादयः न भवन्तु एतस्यापि निराकरणं जातम्। अधुना अणादयः अणादिप्रत्ययः अर्थात् तद्धितप्रत्ययः ते न भवन्तु एतदर्थम् अत्र विचारः क्रियते। अणादयस्तर्हि तिङन्तात् मा भुवन् एतदर्थम् एतस्य अधिकारः क्रियते। अत्र एतस्य व्याख्यानं कैयटः करोति अतीव शोभनतया। यथैष गर्गस्य अपत्यमितादौ अपत्यवत् संबंधादि संभवः एवं पचति यः तस्यापत्यं सर्वनाम प्रत्यवमृष्ट तिङन्तार्थाधार संबंध संभवः इति भावः। यतोहि कथनात् पूर्वं विचारणीयं भवति। यदा अत्र उपगोरपत्यम् औपगवः इति भवति, तथैव किं पचति इत्यस्य अपत्यार्थे किं तथा भवितुमर्हति वा न वा भवितुमर्हति। अत्र तु भाष्यकारेण उक्तम् अणादयः तर्हि तिङन्तात् मा भूवन् इति प्रातिपदिकात् इत्यधिकारः कथितः वर्तते। यथैव गर्गस्य अपत्यम् इति अपत्य संबंधादि संभवः गर्गपदेन, अतः अपत्यार्थक अत्र यय प्रत्यय निरूपित प्रकृतित्वं गर्ग शब्दे भवति। अण प्रत्यय अपत्यार्थक अण प्रत्यय निरूपित प्रकृतित्वं उपगु इत्यत्र भवति। तथैव अपत्यार्थक अण प्रत्यय निरूपित प्रकृतित्वं पचति इति तिङन्ते भवितुमर्हति न वा भवितुमर्हति विचारणीयमस्ति। एवं पचति यः तस्यापत्यम् इति यदा तत्पदेन तस्य ग्रहणं क्रियते। प्रश्नः भवति तत्पदेन उपस्थितस्यैव ग्रहणं भवति, कथम् एतस्य ग्रहणं पचति यः तस्यापत्यम् इत्यर्थः गृहीतस्य उच्यते सर्वनाम प्रत्यवमृष्ट तिङन्तार्थाधार संबंधेन। यतोहि सर्वनाम यद् वर्तते बुद्धिस्थस्य परामर्शकं भवति सर्वनाम। तो बुद्धौ अत्र पचति यः इति वर्तते, तर्हि अत्र तस्य इति पदेन पचति यः इत्यस्य ग्रहणं क्रियेत। अपत्यार्थे अत्र पचति इत्यनेन तत्र अण् प्रत्ययः स्यात्। अतएव कैयटः अत्र समादधाति सर्वनाम प्रत्यवमृष्ट तिङन्तार्थाधार संबंध संभवः इति भावः। अत्र प्रश्नः भवति यतो तस्यापत्यम् अत्र तस्य इत्यत्र षष्ठी वर्तते, ननु षष्ठ्यन्तात् अपत्ये प्रत्ययः विधीयते, सर्वनामश्चात्र तत्र षष्ठ्यन्तत्वं न तिङन्तस्य वर्तते, कथं भवितुमर्हति। अत्र पचति इति षष्ठ्यन्तं न भवति, तर्हि कथं भवितुमर्हति। अत्र अणादिप्रत्ययः उच्यते नैष दोषः।
गर्गस्य अयम इत्यत्रापि वाक्य गोचरा ऐसा षष्ठी संबंधस्य गर्गस्य अयम अत्रापि वाक्येन तत्र षष्ठी संबंध अत्र ज्ञायते। तो अत्र गर्गस्य अयम इत्यत्रापि वाक्य गोचरा एव षष्ठी संबंधस्य प्रदर्शना यथा उपादीयते तथैव प्रत्ययः यः वर्थ भवति तत्प्रातिपदिकात् एव उत्पद्यते। लुग विधानद्वारेण आचार्यः स्वाभाविकीं प्रत्ययस्य अनुत्पत्तिम् आचष्टे। लुक आदाय तो लिंग विधानद्वारेण आचार्यः स्वाभाविकीं प्रत्ययानुत्पत्तिम् आचष्टे अर्थात लुक भवति अर्थात तस्मात् प्रत्ययस्य उत्पत्तिर्न भवति। लुक इत्यस्य यतो हि पूर्वं तत्र विधानं स्यात् अनन्तरं लोपः स्यात् तर्हि यः शब्दनित्यत्ववादी वर्तते सः तस्मिन् विषये तस्य प्रत्ययस्य अनुत्पत्तिरेवाङ्गीकरोति। तो तस्य इति तु षष्ठी निर्देशः संबंधे प्रत्यय विधानार्थः न तु षष्ठ्यन्तात् प्रत्ययोत्पत्त्यर्थः। तो तस्यापत्यम् इत्यत्र यतस्य इति पदं षष्ठ्यन्तात् प्रकृतेः षष्ठ्यन्तायाः प्रकृतेः अत्र अणादि प्रत्ययः भवतु तदर्थम् अत्र तस्य इति नास्ति। तर्हि किमर्थं वर्तते तस्य इत्यनेन षष्ठी निर्देशः संबंध बोधनाय। तो संबंध प्रत्ययार्थः संबंध प्रत्यय विधानार्थः अत्र तथा स्वरूपं वर्तते अर्थात् तत्संबंधिनः इत्यर्थे अत्र अण् प्रत्ययः भवति। एवं रीत्या अत्र पचति यः इत्यनेन षष्ठ्यर्थोऽपि तथा संबंधी रूपः षष्ठ्यर्थः ज्ञायते तेन तत्र अणादि प्रत्ययः भवितुमर्हन्ति ते न भवन्तु इति कृत्वा अत्र ज्ञाप्रातिपदिकात् इत्युक्तं वर्तते इति तत्र कथितं वर्तते। तस्मिन् विषयेपि नागे तत्र प्रतिपादयति अत्र भाष्यकारः अपत्यादिषु अर्थेषु अणादयः विधीयन्ते न च तिङन्तस्य अपत्यादिभिर्योगः अस्ति। भवतूनां यथा कथञ्चित् भवतः सः अर्थः अत्र गृहीतः किन्तु अपत्यादिषु अर्थेषु अत्र अणादयः भवितुमर्हन्ति। यथा गर्गस्य अपत्यम् इत्यत्र गर्गस्य अभिसंबन्धः अपत्याद्यर्थे वर्तते। गर्ग निरूपित अपत्यत्वं यत्र वर्तते अन्तरापत्यत्वं गोत्रापत्यत्वं इवापत्यत्वं तत्र तथा संबंधः तत्र सिद्ध्यति तेन तद्रीत्या ते प्रत्ययः तम् उद्दिश्य विधीयन्ते तेन गार्ग्यः इति भवति गार्ग्यायणः इति भवति। एवं रूपेण तत्र सर्वे सिद्धन्ते। न तिङन्तस्य अपत्यादिभिर्योगः अस्ति। तिङन्तेभ्यः अपत्यादि सम्बन्धानां योगः न भवितुमर्योगः सम्बन्धः न भवितुमर्हति इति कृत्वा तथा न जायते। अतएव अत्र न च इति प्रतीकमादाय अत्र वदति कैयटः क्रियाप्रधानत्वात् आख्यातस्य। तिङन्तं पदं यद् वर्तते तत्र क्रियाप्रधानं वर्तते तस्माच्च असत्त्वभूतत्वात् अपत्यादिभिः सम्बन्धः भावः साधनस्यापि क्रियां प्रति गुणभावात् अपत्यादिभिर्योगः नास्ति इत्युच्यते। शब्दान्तरात् परामृष्टस्य शब्दान्तर परामृष्टस्य साधनस्य अपत्यादि योगः यद्यपि भवितुमर्हति किन्तु तिङन्त प्रतिपाद्य साधनस्य अपत्यादि सम्बन्धः न भवितुमर्हति। न यथा पाचकस्य अपत्यं संबंध प्रतिपत्तिं पचति अपत्यम् इत्यस्य भवति। पाचक इत्यस्य वर्तते न पाचकस्य अपत्यम् इति तु संबन्धस्य प्रतीतिः भवितुमर्हति किन्तु पचति अपत्यम् इत्यनेन तथा अपत्यं पचति इति स्वरूपं स्यात् तेन सम्बन्धसाध्यत्र प्रतीतिः न भवितुमर्हेत्। फलतः अत्र न कश्चन दोषः अर्थात् ज्ञाप्रातिपदिकात् इत्यस्य अधिकारस्य एतदपि फलम् उचितं नास्ति। अत्रैव विरम्यते। आगामिदिने पुनः एतस्मिन् विषये वयं चर्चां करिष्यामः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।